नमस्ते प्रिय प्रेक्षकाः। अत्र त्रिग्रहयोगचर्चामेव वयं कुर्मः। अत्र त्रिग्रहयोगे अस्मिन् योगे केन्द्रग्रहाः चन्द्रः, कुजः, शनिश्च भवति। अतः तेषां योगाद् जातः नरः कीदृशः भवति, अस्य रीतिः, भावः, स्वभाव, विशिष्टता अथवा वैचित्र्यता वर्तते इत्येव अस्माद् श्लोकाद् अवगन्तुं ज्ञातुं शक्यते। प्रथमः अहं श्लोकं पठामि, भवन्तः शृण्वन्तु। बाल्ये मृतजननीगः क्षुद्रो विषमश्च लोकविद्युष्टः जायेत नरो योगे भूसुत शशिभास्करसुधानां। भूसुतः इत्यस्य कुजः इत्यर्थः, अङ्गारकः। शशिः चन्द्रः। भास्करसुधः इत्यस्य सूर्यपुत्रः शनिः इत्यर्थः। अतः भूसुत शशि भास्करसुधानां येषां योगे जातः जनः कीदृशः नरः भविष्यति। बाल्ये मृतजननीगः, अस्य बाल्यकाले एव शैशवे एव अस्य मातुः मरणं भविष्यति इति आचार्यः वदति। मृतजननीगः मृतमातृयुक्तः भवति। शैशवे एव अस्य माता विनष्टा भविष्यति इत्यर्थः। सः मातृहीनः भवति। मातुः स्नेहं, वात्सल्यम् अथवा सामीप्यं सम्यक् रीत्या बाल्यकाले एव अस्य न लभते इत्यर्थः। पुनः सः क्षुद्रः भवति। अत्र क्षुद्रः इत्यस्य सः क्रूरः भवति, क्रूरस्वभावयुक्तः भवति इत्यर्थः। पुनः सः विषमश्च भवति, सः विषमयुक्तः भवति। सः अधमः, अल्पश्च भवति इत्यर्थः। पुनः सः लोकविद्युष्टः भवति, सः लोकैः जनैः विद्युष्टः भवति। विशेषेण द्वेष्टः, विद्युष्टः इत्यर्थः। सः जनाः तस्योपरि विद्वेषयुक्ताः भवन्ति इत्यर्थः। एतादृशः नरः एव त्रिग्रहयोगे भविष्यति। चन्द्र कुज शनि योगे जातः पुमान् ईदृशः भवति। आचार्यः स्पष्टीकरोति। धन्यवादः।